ఓం శ్రీ సాయిరామ్. భగవాన్ శ్రీ సత్యసాయి బాబా వారి దివ్య చరణార విందాలకు అనంతకోటి ప్రణామాలు సమర్పించుకుంటూ ప్రేక్షక శ్రోతలందరినీ ఈనాటి వేదం శిక్షణ తరగతికి సాదరంగా ఆహ్వానిస్తున్నాం. ఈనాడు మనం శిక్షావల్లిలోని 3వ భాగాన్ని నేర్చుకోబోతున్నాం. భాగంలోకి వెళ్లే ముందు గణపతి ప్రార్థనతో కార్యక్రమాన్ని ప్రారంభిద్దాం. गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम. నేను ఒకసారి చెప్తాను, మీరు తిరిగి దాన్ని 2 సార్లు రిపీట్ చేయండి. సయ ఏషోంతరహృదయ सय एषोऽन्तरहृदय सय एषोऽन्तरहृदय ఆకాశః आकाशः आकाशः సయ ఏషోంతర్హృదయ ఆకాశః सय एषोऽन्तरहृदय आकाशः सय एषोऽन्तरहृदय आकाशः తస్మిన్నయం तस्मिन्नयं పురుషో మనోమయః पुरुषो मनोमयः తస్మిన్నయం పురుషో మనోమయః तस्मिन्नयं पुरुषो मनोमयः तस्मिन्नयं पुरुषो मनोमयः తస్మిన్నయం పురుషో మనోమయః तस्मिन्नयं पुरुषो मनोमयः तस्मिन्नयं पुरुषो मनोमयः అమృతో హిరణ్మయః अमृतो हिरण्मयः అంతరేణ తాలుకే अन्तरेण तालुके య ఏషస్తన ఇవావలంబతే य एषस्तन इवावलम्बते సేంద్రయోనిః सेन्द्रयोनिः యత్రాసౌ కేశాంతో यत्रासौ केशान्तो వివర్తతే विवर्तते యత్రాసౌ కేశాంతో వివర్తతే यत्रासौ केशान्तो विवर्तते వ్యపోహ్య శీర్షకపాలే व्यपोह्य शीर्षकपाले భూరిత్యగ్నౌ ప్రతితిష్ఠతి भूरित्यग्नौ प्रतितिष्ठति భువ ఇతి వాయౌ भुव इति वायौ మొదటి నుంచి ఇక్కడ వరకు ఒకసారి కలిపి చెప్పుకుందాం. సయ ఏషోऽन्तర్హృదయ ఆకాశః तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अंतरेण तालुके
य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ सुवरित्यादित्ये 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 मह इति ब्रह्मणि मह इति ब्रह्मणि मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति स्वाराज्यम् आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् आप्नोति मनसस्पतिम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः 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 श्रोत्रपतिर्विज्ञानपतिः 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 एतत्ततो भवति एतत्ततो भवति एतत्ततो भवति आकाशशरीरं ब्रह्मा आकाशशरीरं ब्रह्मा आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामम् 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 मन आनन्दम् मन आनन्दम् मन आनन्दम् सत्यात्मप्राणारामं मन आनन्दम् सत्यात्मप्राणारामम् मन आनन्दम् सत्यात्मप्राणारामम् मन आनन्दम् शान्तिसमृद्धममृतम् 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 इति प्राचीनयोग्योपास्वा इति प्राचीनयोग्योपास्वा इति प्राचीनयोग्योपास्वा ఈ పారాగ్రాఫ్ మొత్తం ఒకసారి కలిపి చెప్పుకుందాం. సువరిత్యాదిత్యే मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामम् मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षम् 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 द्यौर्दिशो वान्तरदिशाः द्यौर्दिशो वान्तरदिशाः द्यौर्दिशो वान्तरदिशाः पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा अग्निर्वायुरादित्यश्चन्द्रमा अग्निर्वायुरादित्यश्चन्द्रमा
आदित्यश्चन्द्रमा नक्षत्राणि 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 अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो आप ओषधयो आप ओषधयो वनस्पतया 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 आप ओषधयो वनस्पतया आप ओषधयो वनस्पतया आप ओषधयो वनस्पतया आकाश आत्मा आकाश आत्मा आकाश आत्मा आप ओषधयो वनस्पतया आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् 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 अथाध्यात्मम् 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 प्राणो व्यानोपाना प्राणो व्यानोपाना प्राणो व्यानोपाना उदानः समानः उदानः समानः उदानः समानः प्राणो व्यानोपान उदानः समानः प्राणो व्यानोपान उदानः समानः प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रम् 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 मनोवाक्त्वक् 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 चक्षुश्रोत्रं मनोवाक्त्वक् चक्षुश्रोत्रं मनोवाक्त्वक् चक्षुश्रोत्रं मनोवाक्त्वक् चर्ममागुंसग्स्नावास्थिमज्जा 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 एतदधिविधाय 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 ऋषिरवोचत् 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 एतदधिविधाय ऋषिरवोचत् एतदधिविधाय ऋषिरवोचत् एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा पाङ्क्तं वा पाङ्क्तं वा इदगुं सर्वम् इदगुं सर्वम् इदगुं सर्वम् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तेनैव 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 पाङ्क्तग्गस्पृणोतीति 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 पाङ्क्तेनैव पाङ्क्तग्गस्पृणोतीति पाङ्क्तेनैव पाङ्क्तग्गस्पृणोतीति पाङ्क्तेनैव पाङ्क्तग्गस्पृणोतीति ఈ పారాగ్రాఫ్ని మొత్తం మనం ఒకసారి కలిపి చెప్పుకుందాం.
पृथिव्यन्तरिक्षं ज्योतिषो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् चर्ममागुंसग्स्नावास्ति मज्जा एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तेनैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्मा ओमिति ब्रह्मा ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमितीदगुं सर्वम् ओमितीदगुं सर्वम् ओमित्येतत् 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 अनकृतिः स्म वा अनकृतिः स्म वा अनकृतिः स्म वा ओमित्येतदनुकृतिः स्म वा ओमित्येतदनुकृतिः स्म वा ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति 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 ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ఇక్కడ అప్యోశ్రావయేత్యాశ్రావయంతి దాంట్లో అ అనుదాత్తము శ్రా స్వరితము వ అనుదాత్తము మళ్ళీ తర్వాత వచ్చే శ్రావయంతిలో శ్రా స్వరితము ఒకసారి కలిపి చెప్పుకుంటే అప్యోశ్రావయేత్యాశ్రావయంతి अप्योश्रावयेत्याश्रावयन्ति अप्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति అక్కడ వయేత్యాశ్రావయంతిలో వ అనుదాత్తము వయేత్యాశ్రావయంతి वयेत्याश्रावयन्ति वयेत्याश्रावयन्ति अप्योश्रावयेत्याश्रावयन्ति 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 ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओमिति सामानि गायन्ति ओमिति सामानि गायन्ति ओगुं शोमिति ओगुं शोमिति ओगुं शोमिति शस्त्राणि शगुं सन्ति शस्त्राणि शगुं सन्ति शस्त्राणि शगुं सन्ति ओगुं शोमिति शस्त्राणि शगुं सन्ति ओगुं शोमिति शस्त्राणि शगुं सन्ति ओगुं शोमिति शस्त्राणि शगुं सन्ति ओमित्यध्वर्युः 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 प्रतिगरम्
प्रतिगरं प्रतिगरम् ओमित्यध्वर्युः प्रतिगरम् ओमित्यध्वर्युः प्रतिगरम् ओमित्यध्वर्युः प्रतिगरम् ओमित्यध्वर्युः प्रतिगरम् ओमित्यध्वर्युः प्रतिगरम् प्रतिगृणाति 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 ओमित्यध्वर्युः प्रतिगरं प्रतिगृणाति ओमित्यध्वर्युः प्रतिगरं प्रतिगृणाति ओमित्यध्वर्युः प्रतिगरं प्रतिगृणाति ओमिति ब्रह्मा प्रसौति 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 ओमित्यग्निहोत्रम् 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 अनुजानाति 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 ओमित्यग्निहोत्रमनुजानाति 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 ओमिति ब्राह्मणः ओमिति ब्राह्मणः ओमिति ब्राह्मणः प्रवक्ष्यन्नाः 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 ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति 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 ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति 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 ఈ పారాగ్రాఫ్ మొత్తం ఒకసారి మనం కలిపి చెప్పుకుందాం. ఓమితి బ్రహ్మ దగ్గర నుండి. ఓమితి ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओमित्यध्वर्युः प्रतिगरं प्रतिगृणाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति. ఇంతటితో శిక్షావళిలోని 3వ భాగాన్ని మనం పూర్తి చేసుకోబోతున్నాం. పూర్తి చేసుకునే ముందు ఈరోజు నేర్చుకున్న మొత్తం లైన్స్ అన్నీ ఒక్కసారి కలిపి చెప్పుకుందాం. తర్వాత క్షమా ప్రార్థనా మంత్రంతో ఈనాటి భాగాన్ని ముగించుకుందాం. వచ్చే వారం శిక్షావళిలోని 4వ భాగం నేర్చుకుంటాం. సయ ఏషోऽन्तरहृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति
भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् चर्ममागुंसग्स्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचत् पाङ्क्तं वा इदगुं सर्वम् पाङ्क्तेनैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्मा ओमितीदगुं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं शोमिति शस्त्राणि शगुंसन्ति ओमित्यद्वर्युः प्रतिगरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ॐ शान्ति शान्ति शान्तिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व साईश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर हरिः ओम तत्सत् श्री साईश्वरार्पणमस्तु ओम शान्ति शान्ति शान्तिः।